अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। लोकसभा निर्वाचनस्य सप्तमे अन्तिमे च चरणे अद्य सप्तराज्यानां केन्द्रशासितप्रदेशस्य च 57 लोकसभासनेषु मतदानमद्य। निष्पक्ष शान्तिपूर्णमतदानाय च निर्वाचनायोगेन कृता सुदृढा व्यवस्था। अन्तिमचरणक्रमिके मतदाने अद्य मतदातारः प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य केन्द्रीयमन्त्रिणः अनुराग सिंह ठाकुरस्य, कांग्रेस नेतुः मनीष तिवारी इत्यस्य, तृणमूल कांग्रेस दलस्य अभिषेक बनर्जी इत्यस्य अथ विविधदलानां प्रत्याशिनां राजनीतिकभाग्यस्य निर्णयं कुर्युः। प्रवर्तमाने प्रचण्डौष्ण्ये राजधानी दिल्ली महतीं जलसमस्यां सम्मुखीकरोति। दिल्ली प्रशासनेन हरियाणा प्रशासनं पर्याप्तं जलं न प्रदातुम् आरोपितम्। उपराज्यपालः केजरीवाल प्रशासनस्य नीतिः एतदर्थं कारणत्वेन प्रतिपादितवान्। भाजपादलेन अपि केजरीवालस्य कुप्रबन्धनं कट्वालोचितम्। उत्तरपूर्ववर्ति भारते अग्निवृष्टिः इव जायमाना। दिल्ली, पंजाब, हरियाणा, राजस्थान, उत्तर प्रदेश, बिहार, छत्तीसगढ़, ओडिशा इत्येतानि राज्यानि समेत्य देशस्य विविधभागेषु भीषणातपस्य प्रकोपः। 50 जनाः मृत्युमुपगताः। संयुक्तराज्य देशस्य राष्ट्रपतिः बाइडेन् इत्येषः गाजायां युद्धविरामस्य नूतनं प्रस्तावं प्रस्तुतवान्। उक्तवान् च युद्धं समापयितुं समयः आगतः अस्ति। हमास पक्षतः अपि सकारात्मक प्रतिक्रिया। भारतीयः मुष्टिक्रीडकः निशांत देवः पेरिस ओलिम्पिक क्रीडायां स्वस्थानं सुनिश्चितं कृतवान्। पुरुषवर्गे भारतपक्षतः पेरिस ओलिम्पिक क्रीडायां प्रविष्टः प्रथमः क्रीडकः अस्ति असौ। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी तमिलनाडु राज्यस्य कन्याकुमार्यामस्ति, यत्र असौ विवेकानंद रॉक मेमोरियल स्थिते मण्डपम् इत्यत्र ध्यानावस्थितः अस्ति, साधनारतः च अस्ति। ध्यान साधनाक्रमे प्रधानमंत्री कठोरनियमान् तत्र आचरति। लोकसभा निर्वाचनस्य सप्तमक्रमपराय अन्तिमचरणाय च मतदानम् अद्य भवेत्। सप्तराज्येषु एकस्मिन् च केन्द्रशासितप्रदेशे आहत्य 57 लोकसभासनेषु अद्य मतदानं संकल्पितमस्ति। अद्य तावत् पञ्जाबराज्यस्य सर्वासु 13 लोकसभासनेषु मतदानं भवेत्। एतस्मिन् हि अन्तिमचरणे वाराणसी लोकसभासनम् अपि सम्मिलितमस्ति। एतस्मादेव आसनात् प्रधानमन्त्री क्रमशः तृतीयवारं निर्वाचने सहभागितां करोति। सप्तमे चरणे आहत्य 4,900 प्रत्याशिनः स्वीयं भाग्यं परीक्षन्ते। अन्तिमचरणे तावत् प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय मंत्री अनुराग सिंह ठाकुरः, ममता बनर्जी इत्यस्याः भ्रातृजः अभिषेक बनर्जी, लालू प्रसादस्य पुत्री मीसा भारती, अभिनेत्री कंगना रनौत इत्येषा, रवि किशन शुक्लः, निशिकांत दुबे इत्येते नेतारः निर्वाचनसङ्गरे सन्ति। अद्य तावत् मतदानसमाप्तेः अनन्तरम् एप्रिल मासस्य 19 दिनाङ्कात् समारब्धा मतदानप्रक्रिया एषा हि समाप्ता स्यात् इति।
केन्द्रीय गृहमन्त्री अमित शाहः च गतदिने आन्ध्रप्रदेशस्य यात्रावधौ तिरुपति बालाजी मन्दिरे भगवतः समर्चनाम् अकरोत्। अद्य तावत् अन्तिमचरणपरं मतदानमस्ति। सर्वराजनीतिकदलानि अधुना परिणामाय प्रतीक्ष्यमाणानि सन्ति। परिणामाः च जून् मासिके 4 दिनाङ्के प्रकाशयिष्यन्ते। तावत् प्रतीक्षाकालस्य अस्य सदुपयोगं कुर्वन्तः नेतारः अधुना ध्यानादिषु भगवदाराधनायां च संलग्नाः सन्ति। तावत् एतस्मिन् क्रमे केन्द्रीयमन्त्री पीयूषगोयलः, लोकसभाध्यक्षः ओम बिरलाः च राजस्थानराज्यस्य मुख्यमन्त्रिणा भजनलाल शर्मणा सह मेहन्दीपुर बालाजी मन्दिरे पूजां कृतवन्तौ। भगवदाराधनाक्रमे अन्यदलनेतारः अपि न सन्ति पृष्ठतः। कांग्रेस दलस्य महासचिवपदासीना प्रियंका गान्धी हिमाचलप्रदेशस्य शिमलास्थिते जाखू मन्दिरे भगवतः हनुमतः दर्शनम् अकरोत्। सा मन्दिरे देशकल्याणाय जनकल्याणाय च कामनां कृतवती। सहैव असौ तत्र स्थितान् जनान् अपि सम्मिलितवती। मतदानस्य सप्तमचरणस्य समाप्तेः अनन्तरं कांग्रेस दलं सञ्चारवाहिनीषु, जनसञ्चारपटलेषु वा एक्जिट पोल इति सम्भाव्य परिणामाकलनस्य वादविवादेषु विमर्शेषु स्वप्रवक्तीन् न प्रेषयिष्यति। कांग्रेस दलानुसारं परिणामोद्घोषणात् पूर्वं किमपि सार्वजनिकम् अनुमानं कृत्वा चर्चायां भागग्रहणस्य किमपि औचित्यं नास्ति। कांग्रेस दलं जून मासस्य 4 दिनाङ्कात् पुनः चर्चायां सहर्षं भागं वक्ष्यति। हिमाचलप्रदेशे अपि लोकसभानिर्वाचनाय मतदानम् अद्यैव भवेत्। एतत् हि लोकसभानिर्वाचनस्य अन्तिमं चरणमस्ति। एतस्मिन् सन्दर्भे हिमाचलप्रदेशस्य मुख्यनिर्वाचनाधिकारी मनीष गर्गः गतदिने संसूचितवान् यत् निर्वाचनाय सर्वविधसज्जताः पूर्णाः सन्ति। सुरक्षायाः सुदृढा व्यवस्था, मतदानकेन्द्रेषु च आधारभूताः सुविधाः उपलब्धाः तत्र कारिताः सन्ति इति। लोकसभा निर्वाचनस्य सप्तमे अन्तिमे च चरणे मतदानाय ओडिशाराज्यमपि अस्ति सिद्धम्। ओडिशायां मतदानकर्मिणः तावत् ईवीएम यन्त्रैः सह मतदानकेन्द्राणि प्रति प्रेषिताः आसन्। अवधानयोग्यमस्ति यत् ओडिशाराज्ये 6 लोकसभासनेषु अथ 42 विधानसभासनेषु अद्य मतदानं भवेत्। राज्ये आहत्य 57,810 मतदानकेन्द्राणि स्थापितानि। मतदानप्रक्रिया तावत् प्रातः 7 वादने आरभेत। एकतः आकाशात् अग्निः वर्षति, अपरतः दिल्लीवासिनः जलाय संघर्षं कुर्वन्तः सन्ति। दिल्ल्यां निवसन्तः जनाः जलकोषयानस्य पृष्ठे धावन्तः जलसंग्रहणं च कुर्वन्तः दृश्यन्ते। दिल्ल्यां संगमविहार, बलजीतनगर, करोलबागादिषु क्षेत्रेषु जलापूर्तिः बाधिता अस्ति। जलकोषयानपृष्ठतः जनानां दीर्घपङ्क्तयः सिद्ध्यन्ति यत् दिल्लीजनाः कथं जलेन विना त्रस्ताः सन्ति इति। दिल्ल्यां जलसङ्कटमालक्ष्य उपराज्यपालः वीके सक्सेनाः केजरीवाल प्रशासनम् आक्षिप्तवान्। सः उक्तवान् यत् दिल्ल्यां जलसङ्कटस्य उत्तरदायी हरियाणा, उत्तरप्रदेशः च न स्तः, अपितु केजरीवाल प्रशासनस्य नीतिः एव अत्र कारणभूताः सन्ति। दिल्ली में पानी को लेकर दिल्ली सरकार का बेहद गैर जिम्मेदाराना रवैया देखने को मिल रहा है। आज दिल्ली में महिलाएं, बच्चे, बूढ़े और जवान अपनी जान जोखिम में डालकर एक बाल्टी पानी लेने के लिए टैंकरों के पीछे भागते दिखाई दे रहे हैं। देश की राजधानी में ऐसा हृदय विदारक दृश्य देखने को मिलेगा, इसकी शायद कभी किसी ने कल्पना भी नहीं की होगी। रेमल चक्रवात कारणात् मणिपुरे स्थितिः भयावहा अस्ति। राज्यस्य इम्फाल उपत्यकायां प्रचण्डवृष्ट्या जलप्लावेन सहस्रशः जनाः प्रभाविताः अभवन्। इम्फाल नद्याः अतिप्रवाहकारणात् अनेकानि क्षेत्राणि जलमग्नानि अभवन्, अथ च शतशः गृहेषु जलं प्रविष्टम्। प्रचण्डवृष्ट्या इम्फालस्य अनेकेषु क्षेत्रेषु जलप्रलयस्थितिः अस्ति। नागरं, देवलाहेण्ड इति क्षेत्रयोः जनान् उद्धर्तुं निष्कासनस्य च प्रक्रिया प्रवर्तते। भारतीयः मुष्टिक्रीडकः निशान्तदेवः पेरिस् ओलिम्पिक् क्रीडायां स्वस्थानं सुनिश्चितम् अकरोत्। मुष्टी ओलिम्पिक् निर्णायकक्रीडायाः 71 किलोग्राम वर्गस्य स्पर्धायाः उपान्त्यचक्रे निशान्तेन मोल्दोवा देशस्य
वासिल सेबोटारी इत्येषः 5-0 इत्यङ्कैः पराजित्य तत्र स्वस्थानं सुरक्षितं कृतम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।